इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका लता आदौ मुख्य वार्ताः प्रधानमन्त्री नरेन्द्रमोदी अद्य अमेरिकायाः राष्ट्रपतिना समं मेलनं करिष्यति। वाशिंगटन नगरे आयोक्ष्यमाणे क्वाड सम्मेलने अपि असौ अद्य सहभागं करिष्यति। प्रधानमन्त्रिणः अमेरिकायाः उपराष्ट्रपतिना समं मेलनम् मुक्तभारत प्रशान्त क्षेत्रस्य विकासाय चर्चा जाता। प्रधानमन्त्रिणः मोदिनः ऑस्ट्रेलिया जापानयोः समकक्षाभ्यां समं चर्चा। अनेके पारस्परिक हितविषयाः चर्चिताः। राष्ट्रपतिः रामनाथकोविन्दः गतवर्षीयान् राष्ट्रिय सेवा योजना पुरस्कारान् प्रदत्तवान्। अन्तर्जालमाध्यमेन राष्ट्रपतिभवने कार्यक्रमस्य आयोजनम् अपि च देशे साम्प्रतं यावत् 15,84,00,000,000,000 सूच्यौषधं प्राप्तवन्तः। स्वस्थतामिति समेध्य 97.78 परिमिता संवृत्ता। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतोदृशा न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यं स्वीकुर्वन्तु, असावधानतां नैव आचरन्तु, सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानता अपि। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी अमेरिकायाः प्रधानमन्त्रिणा जो बाइडेन अमेरिकायाः राष्ट्रपतिना जो बाइडेन इत्यमुना समं मन्त्रणां करिष्यति। द्वयोः नेत्रोः मध्ये प्रथमा इयं मन्त्रणा कतिपयहोरानन्तरमेव आयोक्ष्यते। वाशिंगटन नगरे आयोक्ष्यमाणे अस्मिन् सम्मेलने क्वाड देशानां समेपि नेतारः सहभागितां करिष्यन्ति। अमेरिकायाः राष्ट्रपतेः पदस्य सम्भालनानन्तरं जो बाइडेन इत्यस्य अथ प्रधानमन्त्रिणः मोदिनः मध्ये प्रथमं एतत् मेलनं भविष्यति। सूचनानुसारं अस्मिन् क्वाड सम्मेलने कोरोना स्थितिः चर्चिष्यते। एतस्य निराकरणाय समाह्वान विषयः अफगानिस्तानस्य स्थितिः, सीमासु आतंकवादः अथ पर्यावरण परिवर्तनादि विषयाः सविस्तरं चर्चिष्यन्ते। एतदतिरिच्य प्रधानमन्त्री नरेन्द्रमोदी श्वः संयुक्त राष्ट्र महासभायाः प्रथमं सत्रं सम्बोधयिष्यति। प्रधानमन्त्री नरेन्द्रमोदी संयुक्तराज्यामेरिकायाः उपराष्ट्रपतिपदासीनया कमला हैरिस इत्यनया समं मिलितवान्। गतरात्रौ वाशिंगटन नगरे एतत् मेलनं समाचरितम्। द्वयोः नेत्रोः प्रथमं एतत् मेलनम् आसीत्। नेतृद्वयं कोरोना स्थितिं चर्चितवत्। महामार्याः उन्मूलनाय प्रवर्तमाने कार्याचरणविषये अपि चर्चा विहिता। सममेव महामारिकाले अमेरिकायाः समर्थनाय प्रधानमन्त्रिणा अमेरिकायाः अनुशंसा कृता। अमेरिकायाः उपराष्ट्रपतिना भारते प्रवर्तमानं कोरोना सूच्यौषध प्रयोगाभियानं प्रशंसितम्। तत्रैव सूच्यौषधस्य अन्यदेशेषु निर्यातम् अभिलक्ष्य भारतस्य प्रशंसा अपि तया कृता। अत्रान्तरे उभौ नेतारौ अभिनव प्रौद्योगिक्याः आपूर्तिम् अवलम्ब्य भारत अमेरिकायाः अथ क्वाड देशानां प्रयासाय बलं प्रदत्तवन्तौ। प्रधानमन्त्री नरेन्द्रमोदी ऑस्ट्रेलियायाः प्रधानमन्त्रिणा स्कॉट मॉरिसन इत्यमुना समं द्विपक्षीयां वार्तां कृतवान्। वाशिंगटन नगरे समायोक्ष्यमाणात् क्वाड सम्मेलनात् पृथक् एतत् उपवेशनम् आसीत्। महामार्याः अनन्तरं प्रथमा इयम् उभयोः नेत्रोः मध्ये मन्त्रणा संजाता। अत्र उपवेशने नेतृद्वयम् अन्तरा द्विपक्षीयाः विषयाः, क्षेत्रीयाः अथ वैश्विक महत्वपरकाः विषयाः चर्चिताः।
द्वयोः देशयोः मध्ये अनुक्रमं प्रवर्तमानाः सकारात्मकाः उच्चस्तरीयाः मन्त्रणाः आलक्ष्य उभौ नेतारौ तोषं प्रकटितवन्तौ। नेतृभ्यां पारस्परिक हित प्रकरणेष् प्रवर्तमाना प्रगतिः समीक्षिता। अत्रान्तरे पर्यावरणस्य अनुकूल प्रविधि प्रदानाय सम्भाव्यता विषयः अपि चर्चितः। प्रधानमन्त्री श्रीमोदी जापानस्य स्वीयं समकक्षं योशिहिदे सुगां मिलितवान्। इयं मन्त्रणा वाशिंगटन नगरे सम्पन्ना। उभौ नेतारौ संस्कृति वाणिज्य विषयान् समेत्य अनेकेष् विषयेष् चर्चां कृतवन्तौ। एतदतिरिच्य भारत प्रशान्त क्षेत्रं क्षेत्रीय विकासादि विषयं समेतानि प्रकरणानि चापि चर्चितानि। श्रोतारः संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः रामनाथ कोविन्दः अद्य राष्ट्रिय सेवा योजना पुरस्कारान् प्रदत्तवान्। गतवर्षीयः पुरस्कार प्रदान कार्यक्रमः एषः अन्तर्जालमाध्यमेन राष्ट्रपति भवने आयोजितः आसीत्। सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः, युवा कल्याण खेल राज्यमन्त्री निशित प्रमाणिकः अपि नवदेहल्याः सुषमा स्वराज भवनात् अस्मिन् कार्यक्रमे सहभागं कृतवन्तौ। अत्रान्तरे सूचना प्रसारण मन्त्री उक्तवान् यत् युवानः भारतस्य भविष्य निर्मातारः सन्ति। राष्ट्रिय सेवा योजना माध्यमेन सेवां कुर्वन्तः जनाः महामारिकाले यथाशक्ति सहायतां कृतवन्तः। राष्ट्रिय सेवा योजनान्तर्गतं प्रवर्तमानाः गतिविधयः राष्ट्रनिर्माणे महत्सहायकाः सन्ति। तेन कथितं यत् सेवाकार्ये लग्नाः जनाः विविधास् विकास परियोजनास् कार्यं कुर्वन्तः सन्ति, येन ग्रामवासिनः लाभान्विताः भवन्ति। राष्ट्रव्यापि सूच्यौषध प्रयोगाभियानस्य अन्तर्गतं साम्प्रतं यावत् 15 लक्षाधिक 84 कोटि जनेभ्यः सूच्यौषधं प्रदत्तम्। विगतास् 24 होरास् 20,000+2,70,00,000 संख्याकाः जनाः सूच्यौषधं स्वीकृतवन्तः। सक्रिय प्रकरणानां प्रतिशतता 0.87 परिमिता संवृत्ता। देशे सक्रिय प्रकरणानां संख्या प्रायः 3,00,000+ संजाता अस्ति। विगते नक्तन्दिवे 82,300+ परिमितानि महामार्याः नवानि प्रकरणानि समक्षम् आयातानि। स्वस्थतामितिः च समेध्य 97.78 मिता संजाता अस्ति। 32,500+ प्रायाः रोगिणः स्वस्थाः अभूवन्। मन्त्रालयस्य अनुसारं परीक्षणस्य कार्यं सजवं प्रचलति। अधुनावधि प्रायः 99,55,000,000+ कोरोना परीक्षणानि विहितानि। प्रशासनेन उक्तमस्ति यत् दिव्यांगजनाः वरिष्ठनागरिकाः यदि सूच्यौषध केन्द्रेष् गत्वा सूच्यौषध प्रापणे कठिनताम् अनुभवन्ति यत् गृहं गत्वा तेभ्यः सूच्यौषध प्रदानस्य सुविधा प्रदातव्या। वार्ताहरान् सम्बोधयन् नीत्यायोगस्य सदस्यः वीके पॉल सूचितवान् यत् प्रशिक्षितानां स्वास्थ्यकर्मिणाम् अवधाने आवश्यकतानुभवद्भ्यः जनेभ्यः कोरोनारोधि सूच्यौषध प्रदानस्य प्रावधानं प्रशासनेन गृहे एव कृता अस्ति। स्वास्थ्य सचिवः राजेशभूषणः राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च अस्मिन् सम्बन्धे विशेष प्रबन्धनाय पत्रं लिखितवान्। केन्द्रप्रशासनम् उक्तवान् यत् अद्यावधि राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च 39,00,000+ संख्याकाः सूच्यौषधमात्राः प्रदत्ताः। स्वास्थ्यमन्त्रालयः सूचितवान् यत् साम्प्रतमपि राज्यानां केन्द्रशासित प्रदेशानाम् अथ चिकित्सालयानां समीपं 23,00,000 सूच्यौषधानि प्रयोगाय स्थापितानि सन्ति। 85,00,000+ सूच्यौषधमात्राः साम्प्रतमपि राज्येभ्यः प्रदानाय कार्याचरणे सन्ति।